इमां तत्प्रभं कोट्ठीरेन्द्रप्रगलस्तुताभ्युदयनं गारादिभूतोत्तरं शान्तं विश्वमोहनं पशुपति मृत्युञ्जयं भावे यजमान्यमान्याः श्रीमहादेवता परमेश्वर अनुग्रहदोपव कुम्भे भव महादेवताभ्यो नमः। कुम्भे आधारशक्त्यै नमः, अनन्तासनाय नमः, सिंहासनाय नमः, लोहासनाय नमः, पद्मासनाय नमः, विमलासनाय नमः। ॐ हृदयुगाय नमः, ॐ त्रेतायुगाय नमः, ॐ द्वापरयुगाय नमः, ॐ कलियुगाय नमः, ॐ गां सोमवासराय नमः, ॐ गां मङ्गलवासराय नमः, ॐ गां बुधवासराय नमः, ॐ गां गुरुवासराय नमः, ॐ गां शुक्रवासराय नमः, ॐ गां शनिवासराय नमः, ॐ गां सूर्यवासराय नमः। ॐ अधिदेवता प्रत्यदेवताभ्यो नमः। मकरमासे नमः, माघमासे नमः, फाल्गुनमासे नमः, चैत्रमासे नमः, वैशाखमासे नमः, ज्येष्ठमासे नमः, आषाढमासे नमः। Take your friends. आवदीरमासे नमः, पूर्वोषामासे नमः, आश्वीनमासे नमः, कृत्तिकामासे नमः, मार्गशीर्षमासे नमः। ॐ उत्तरायणाय नमः, ॐ दक्षिणाय नमः, दक्षिणायणाय नमः। பாப்பா போட்டோ எடுக்கிறோம். रेवति नक्षत्र पर्यन्ताय नमः। इति सिद्धति।